योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासंगिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं चैत्रमासे शुक्लपक्षे शुक्लपक्षे द्वितीयायां सोमवासरे एतदनुसारं मार्च मासस्य 31तमे दिनाङ्के 25 वर्षे विद्याव्यासंगं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्र अवसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं स्वजीवनं मङ्गलं कर्तुं मङ्गलाचरणपूर्वकं विवेकचूडामणिरिति ग्रन्थस्य शुभारम्भं वयं मिलित्वा कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः कथयन्ति ब्रह्मतत्त्वमसि भावयात्मनि। एतस्य प्रकरणस्य मुख्यः विषयः वर्तते ध्यानसाधना। ध्यानसाधना प्रकरणे ध्रुवपङ्क्तिः अस्ति ब्रह्मतत्त्वमसि भावयात्मनि। अत्र यः विषयः अस्माभिः सम्प्राप्तः तत्र अग्रिमे क्रमे आगच्छति जन्मवृद्धिपरिणत्यपक्षय व्याधिनाशनविहीनमव्ययं विश्वसृष्ट्यवविघातकारणं ब्रह्मतत्त्वमसि भावयात्मनि। अत्र जन्म वृद्धि परिणति अपक्षय व्याधि नाशन विहीनम अव्ययम विश्वसृष्टि अवविघात कारणम ब्रह्म
त्वम् असि भावय आत्मनि इति पदच्छेदपूर्वकं कीदृशमिदं ब्रह्मतत्त्वं कीदृशमिदम् आत्मतत्त्वं तत् प्रतिपादयन्ति भगवत्पादाः। अत्र षड्भावविकाराः दर्शिताः सन्ति। षड्भावविकाराः तत्र च उक्तं जन्म वृद्धिः विकारः जरा रोगः एवं च मृत्युः। एतैर्विना आत्मतत्त्वं भवति। अर्थात आत्मतत्त्वस्य न जन्म, आत्मतत्त्वस्य न वृद्धिः, आत्मतत्त्वे न विकारः, आत्मतत्त्वं जरारहितं रोगरहितं मृत्युरहितम्। एतत् षट्कम् अत्र प्रदत्तं वर्तते। इदं षट्कम् आत्मतत्त्वस्य वैशिष्ट्यं प्रतिपादयति। कारणं ब्रह्मतत्त्वम् आत्मतत्त्वम् अव्ययमस्ति। जगदुत्पत्तिस्थितिलयकारणरूपम् इदं ब्रह्मतत्त्वम् आत्मतत्त्वम् इति विश्वसृष्ट्यवविघातकारणम्। एतद् ब्रह्मतत्त्वम् एव त्वम् असि इति अहर्निशम् आत्मनि भावय। अत्र भगवत्पादाः एतादृशस्य आत्मतत्त्वस्य परिचयं कारयन्ति। एतेषु सर्वेषु श्लोकेषु ब्रह्मतत्त्वस्य आत्मतत्त्वस्य यानि विशेषणानि सन्ति, एतस्य ब्रह्मतत्त्वस्य यद् वैशिष्ट्यमस्ति तत्सर्वं सम्यक् प्रकारेण ते निरूपयन्ति। एकैकस्य विशेषणस्य ध्यानं कर्तव्यमस्ति, एकैकस्य विशेषणस्य साधना कर्तव्या अस्ति इति कृत्वा इदं प्रकरणं वर्तते ध्यानसाधना प्रकरणम्। अद्यावधि कुत्रापि आत्मतत्त्वस्य एतावन्ति विशेषणानि सहैव आगतानि इति अस्माभिः न ज्ञातम्। किन्तु अत्र भगवत्पादाः कथयन्ति आत्मतत्त्वस्य ब्रह्मतत्त्वस्य कदापि जन्म न भवति। यथा शिवमहिम्नस्तोत्रे उक्तम् अजन्मानो लोकाः किमवयववन्तोऽपि जगतामधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वं प्रत्यमरवर संशे रत इमे इति विशेषणं यद् दत्तं वर्तते अत्र तेनाधारेण इदं निरूपितं यद् ब्रह्मतत्त्वमपि आत्मतत्त्वमपि जन्मरहितम् अस्ति। एतस्य तत्त्वस्य जन्म न भवति। यदि जन्म न भवति चेत् मृत्युरपि न भवति। साक्षात् सम्बन्धः वर्तते द्वयोः। जातस्य हि ध्रुवो मृत्युः, न जातस्य न मृत्युः, न जायते म्रियते वा कदाचित्, नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतो यं पुराणो न हन्यते हन्यमाने शरीरे। तर्हि जन्म नास्ति चेत् मृत्युरपि नास्ति इति कृत्वा जन्म मृत्युरहितम् इदम् आत्मतत्त्वं तदत्र उक्तम्। तदनन्तरम् आत्मतत्त्वस्य न वृद्धिः भवति, न वृद्धिः भवति चेत् न क्षयः भवति। द्वन्द्वः वर्तते अत्र, द्वन्द्वः। जन्म नास्ति चेत् मृत्युरपि नास्ति, वृद्धिः नास्ति चेत् क्षयः अपि नास्ति।
वृद्धिक्षय इति धर्मौ वृद्धिक्षयौ इति द्वौ धर्मौ शरीरस्य न तु आत्मनः। जन्म मृत्यु इति द्वौ धर्मौ शरीरस्य न तु आत्मनः। एवं च जरारोगरहितौ अर्थात जरा नास्ति चेत् रोगः अपि नास्ति। यस्मिन् कस्मिन्नपि वयसि रोगः भवति, किन्तु जरा वृद्धावस्था अपि एकः रोगः। वृद्धावस्थायां बहवः रोगाः, किन्तु वृद्धावस्था अपि एकः रोगः। अतः अस्माभिः भगवतः श्री सोमनाथस्य मृत्युञ्जयस्य स्मरणं क्रियते। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धनैः इति उच्यते। अत्र बहु उत्तमः क्रमः अत्र दर्शितः वर्तते। जन्म अपि एकः रोगः अस्ति, मृत्युः द्वितीयः रोगः, जरा तृतीयः रोगः, एवं च व्याधिः रोगः। तर्हि अत्र इदम् आत्मतत्त्वं कीदृशं वर्तते? यत् जन्म वृद्धि विकार जरा रोग मृत्युरहितम् आत्मतत्त्वम्। अत्र पुनश्च एकं विशेषणं प्रदत्तं वर्तते। निर्विकारम् इदं तत्त्वम् आत्मतत्त्वं ब्रह्मतत्त्वम्। अत्र विकारः नास्ति। यत्र आकारः अस्ति तत्र विकारः अस्ति, यत्र विकारः अस्ति तत्र संस्कारस्य आवश्यकता भवति। किन्तु आत्मतत्त्वस्य न आकारः चेत् न विकारः, न विकारः चेत् न संस्कारस्य आवश्यकता। कारणं सुसंस्कृतम् आत्मतत्त्वम्। अतः एतस्मिन् श्लोके यानि विशेषणानि प्रदत्तानि आत्मतत्त्वस्य, तेषां सर्वेषामपि विशेषणानां बहु सम्यक् प्रकारेण अनुसन्धानं कर्तव्यम्। अत्र ध्यानं दातव्यं। यदिदम् आत्मतत्त्वं कीदृशम्? आदौ यथा अस्माभिः ज्ञातं यद् भ्रान्तिकल्पितजगत्कलाश्रयं स्वाश्रयं च सद्विलक्षणं निष्कलं निरुपमानवद्धि यद् ब्रह्मतत्त्वमसि भावयात्मनि। तद्वदिदानीम् एतस्मिन् श्लोके पुनः भगवत्पादाः कथयन्ति एतस्य आत्मतत्त्वस्य न जन्म न वृद्धिः न परिणतिः, अर्थात् परिवर्तनम्। एतस्य परिवर्तनं नास्ति। सर्वासु अवस्थासु समानमिदम् आत्मतत्त्वम्। जन्म भवति तस्मिन् समये आत्मतत्त्वस्य यत् स्वरूपं भवति, यदा मृत्युः भवति तदनन्तरमपि आत्मतत्त्वस्य इदमेव स्वरूपं भवति। एतस्मिन् स्वरूपे विकृतिः नागच्छति, परिवर्तनं नागच्छति। अतः अपरिवर्तनशीलम् इदम् आत्मतत्त्वम् इति अत्र उक्तम्। अपक्षय एवं प्रकारेण क्षीणता यथा अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, विनश्यति इति षड्भावविकाराः सन्ति, तद्वदत्रापि उक्तं। जन्म वृद्धि परिणति अपक्षय व्याधि नाशन एतैर्विना इदम् आत्मतत्त्वं राजते, इदम् आत्मतत्त्वं शोभते। विश्वसृष्ट्यवविघातकारणं। पुनश्च अग्रे किमुक्तं? समग्रस्य विश्वस्य उत्पत्तिस्थितिलय इत्येतेषां त्रयाणां मुख्यं कारणं यदस्ति तत् कारणं नाम ब्रह्मतत्त्वम्। अत एव अस्माभिः उच्यते यत् गुरुः साक्षात् परं ब्रह्म। ब्रह्मा विष्णु महेश इति संज्ञया यदा गुरुतत्त्वम् अस्माभिः तत्र निर्दिष्टं, तदनन्तरमपि सन्तोषः न जातः चेत् पुनः साक्षात् परं ब्रह्म एतदपि उक्तं। पश्चात् तस्मै श्रीगुरवे नमः इति अस्माभिः उच्यते। गुरुगीतायां स्कन्दपुराणे अयं श्लोकः वर्तते। तर्हि समग्रस्य विश्वस्य सृष्टिः अर्थात् सर्जनं। सृष्टिशब्दस्य अर्थः भवति सर्जनं। श्रीमद्भागवत महापुराणानुसारं यदि कथनीयं चेत् सृष्टिर्नाम सर्गलीला अर्थात् उत्पत्तिः। तदनन्तरम् अवरक्षणे अवपालने इति धातुः वर्तते। अव उपसर्गः अपि अस्ति,
किन्तु अत्र अवरक्षणे अवपालने। तर्हि पालनं सृष्टेः सर्जनं भवति, पश्चात् तस्याः सृष्टेः पालनं, तदनन्तरं विघात। अत्र विघात अर्थात् नाशः। तर्हि सृष्टेः उत्पत्तिः, सृष्टेः पालनम्, एवं च सृष्टेः संहारः। एतत्त्रयम्, एतस्य त्रयस्य कारणं ब्रह्मतत्त्वमसि भावयात्मनि। एतादृशम् इदं ब्रह्मतत्त्वं वर्तते। अर्थात् शरीरतत्त्वं परिवर्तनशीलम्, आत्मतत्त्वम् अपरिवर्तनशीलम्। दर्शनशास्त्रे तर्कशास्त्रे यथा भावविकाराः दर्शिताः सन्ति, तद्वत् अत्रापि भावविकाराः दर्शिताः सन्ति। अत्र एकमेकमपि यद् कारणं दर्शितं, तानि सर्वाण्यपि कारणानि मिलित्वा शरीरस्य भवन्ति, अपि तु आत्मनः न भवन्ति, ब्रह्मतत्त्वस्य न भवन्ति इमानि कारणानि। अतः इदमुक्तं यत् हे ब्रह्मन्, अयम् आत्मा विकाररहितः निर्विकारः। भगवत्पादाः कथयन्ति, अहं निर्विकल्पो निराकाररूपो विभुर्व्याप्य सर्वत्र सर्वेन्द्रियाणां। निर्वाणषट्के अन्तिमः श्लोकः, महत्वपूर्णः श्लोकः। सर्वेषु श्लोकेषु अन्वयव्यतिरेकपद्धतिः वर्तते, किन्तु अन्तिमे श्लोके केवलान्वयः। तद्वदत्र पुनः भगवत्पादाः कथयन्ति यद् अयम् आत्मा विकारशून्यः। आत्मतत्त्वस्य यानि विशेषणानि सन्ति, तान्येव विशेषणानि ब्रह्मतत्त्वस्य। अत्र वस्तुतः भेदः नास्ति। ब्रह्मतत्त्वं नाम आत्मतत्त्वम्, आत्मतत्त्वं नाम ब्रह्मतत्त्वम्। किन्तु अत्र विशेषतः उक्तं वर्तते ब्रह्मतत्त्वमसि भावयात्मनि। तर्हि इदं ब्रह्मतत्त्वम्, आत्मतत्त्वम् अपरिवर्तनशीलं वर्तते। अत्र परिवर्तनस्य अवसरः नास्ति, विकारस्य अवसरः नास्ति। जन्म नास्ति चेत् मृत्युः नास्ति, वृद्धिः नास्ति चेत् विकारः नास्ति, जरा नास्ति चेत् रोगः नास्ति। एवं प्रकारेण सर्वैः तत्त्वैः इदं तत्त्वं भिन्नं वर्तते। सर्वेभ्यः तत्त्वेभ्यः इदं तत्त्वं भिन्नमस्ति। अस्माकं परितः एवं च अत्र त्रीणि सोपानानि दर्शितानि सन्ति। एतस्य ब्रह्मतत्त्वस्य त्रीणि सोपानानि प्रदत्तानि। उत्पत्तिः, स्थितिः, लयः, एतत्त्रयमत्र दर्शितम्। अर्थात् यस्य उत्थानमस्ति तस्य पतनमस्ति, किन्तु यस्य उत्थानं नास्ति तस्य पतनमपि नास्ति। तर्हि विचारः कर्तव्यः अस्माभिः। आत्मतत्त्वस्य यत् स्वरूपं वर्तते तद् भावविकाररहितमस्ति, भावविकाररहितम्। इदं ब्रह्मतत्त्वम् एव त्वमसि। अतः एतस्य ब्रह्मतत्त्वस्य स्वाध्यायः कर्तव्यः। प्रातः उत्थाय किं कर्तव्यं? ब्रह्ममुहूर्ते जागरणान्ते किं कर्तव्यं? तर्हि भगवत्पादाः कथयन्ति अन्यत् किमपि क्रियते वा न क्रियते, एतस्य ध्यानसाधनाप्रकरणस्य ये केचन श्लोकाः सन्ति, तेषां श्लोकानां यद् अन्तिमं वाक्यं वर्तते तत् स्मर्तव्यम्। ब्रह्मतत्त्वमसि भावयात्मनि, ब्रह्मतत्त्वमसि भावयात्मनि, ब्रह्मतत्त्वमसि भावयात्मनि। एतस्य चिन्तनं कर्तव्यं, दृढीकरणं कर्तव्यम्। अत्र दृढीकरणं नाम च्विप्रयोगः। अदृढं दृढं करोति इति दृढीकरोति। तर्हि अस्माकं चेतसि
यः विचारः दृढः नास्ति, एवं च यः विचारः दृढं कर्तुं प्रेरयन्ति भगवत्पादाः, तद् दृढं कर्तव्यं। ब्रह्मतत्त्वमसि भावयात्मनि वाक्यस्य यः तात्पर्यार्थः वर्तते तस्य बोधः भवति वा न भवति। ब्रह्मतत्त्वमसि भावयात्मनि एतदेव वाक्यं स्मर्तव्यम्। अतः एतस्मिन् सत्ये चिन्तनं कर्तव्यं। यदि किमपि सत्यमस्ति तर्हि ब्रह्म सत्यं, जगन्मिथ्या, जीवो ब्रह्मैव नापरः इति यदुक्तं तेन आधारेण ब्रह्मतत्त्वमसि भावयात्मनि। इदमेकं तत्त्वम्, इदमेकं सत्त्वम्, इदमेकं सत्यं चिरन्तनमस्ति। यस्य चिन्तनं कर्तव्यमस्ति तस्य महिमात्र गीतः वर्तते। पुनश्च भगवत्पादाः अग्रे कथयन्ति, अस्तभेदमनपास्तलक्षणं निस्तरङ्गजलराशि निश्चलं नित्यमुक्तमविभक्तमूर्ति यद् ब्रह्मतत्त्वमसि भावयात्मनि। अत्र अस्तभेदम्, अनपास्तलक्षणं, निस्तरङ्गजलराशि, निश्चलं, नित्यमुक्तम, अविभक्तमूर्ति यद् ब्रह्म तत् त्वम् असि इति आत्मनि भावय इति पदच्छेदः। एते सर्वेपि प्रकाराः, अत्र ये केचन प्रकाराः दर्शिताः सन्ति ते सर्वेपि प्रकाराः भेदरहिताः सन्ति। एतेषु प्रकारेषु भेदः नास्ति, भेदः नास्ति। निर्भेदत्वं, ब्रह्मतत्त्वस्य आत्मतत्त्वस्य अस्तित्वम् अत्र निर्दिष्टं वर्तते। अस्तित्वं बहु महत्वपूर्णः अयं शब्दः वर्तते, अस्तित्वम् इति। अस्ति इति अत्र आस्तिकता दर्शिता वर्तते। अस् धातु अस्ति, अस्, यथा भू धातु अस्ति भूसत्तायां, तद्वद् अस् धातु अपि अस्ति। तर्हि अस्तित्वमस्ति कस्य? एकस्यैव तत्त्वस्य अस्तित्वं वर्तते, ब्रह्मतत्त्वस्य। एकरसात्मिका स्थितिः, ब्रह्मतत्त्वस्य सातत्यं भवति। तत्र वैद्यपरम्परायां यदा शरीरस्य परीक्षणं भवति तस्मिन् समये यन्त्रे विविधाः आकाराः आगच्छन्ति। तत्र एवं प्रकारेण तत्र सोपानानि दर्शितानि भवन्ति। तद् यन्त्रं भवति, अस्माकं शरीरस्य परीक्षणं चलति। एवं च परीक्षणं यदि सम्यक् प्रकारेण चलति चेत् उपरि अधस्ताद्, उपरि अधस्ताद् एवं प्रकारेण तत्र चित्राणि आगच्छन्ति। किन्तु एकं ब्रह्मतत्त्वमस्ति, तस्य सातत्यं वर्तते। सातत्यं समाना रेखा एव वर्तते। प्रारम्भदशायाम् आत्मतत्त्वं यादृशम्, अन्तिमदशायामपि आत्मतत्त्वं तादृशमेव भवति। तत्र परिवर्तनं नास्ति। ऊर्ध्वगतिः अधोगतिः, ऊर्ध्वगतिः अधोगतिः इति शरीरस्य भवति, आत्मनः न भवति। अतः अत्र एकः महत्वपूर्णः शब्दः स्थापितः वर्तते। सः शब्दः वर्तते अनपास्तलक्षणम्, यस्य स्वरूपं कदापि नष्टं न भवति। एवं च एकरसात्मिका स्थितिः, एकरसात्मिका स्थितिः, एक एव रसः। सः रसः कः? ब्रह्मानन्दसहोदरः। अस्माकं संसारे, अस्माकं महानसे, अस्माकं पाकशालायां षड्रसाः भवन्ति। मधुराम्ललवणकटुकषाय तिक्तभेदात्। यदि साहित्यशास्त्रं पठ्यते चेत् तत्र नवरसाः भवन्ति। शृङ्गारहास्यकरुणरौद्रवीरभयानकाः बीभत्सोद्भुतमित्यष्टौ रसशान्तस्तथा स्मृतः। एवं च नवमः रसः पुनः उक्तः, शान्तोऽपि नवमो रसः। पश्चात् भक्तिरसः, प्रेमरसः, एवं प्रकारेण रसवृद्धिः भवति। किन्तु यदा आत्मतत्त्वस्य चर्चा चलति तस्मिन् समये पुनः रसः इति शब्दः आगच्छति चेत् कः रसः? तर्हि एकरसः, एक एव रसः।
सातत्येन चलति, नैरन्तर्येण धैर्येण एकमेव स्वरूपम् आत्मनः, तत्र अन्यत् स्वरूपं नास्ति, एकरसः, एकत्वं। तर्हि एकरसः निस्तरङ्गजलराशि, निस्तरङ्गजलराशि, एतादृशः राशिः वा एतादृशी राशि कदापि नावलोक्यते। यदि जलं भवति चेत् जले तरङ्गः भवत्येव, किन्तु आत्मतत्त्वम् एकं तादृशं तत्त्वं यथा तरङ्गरहितं जलं भवति तद्वद् आत्मनः स्वरूपं वर्तते, निस्तरङ्ग। बहु उत्तमानि विशेषणानि प्रदत्तानि सन्ति। यदा कदापि आत्मतत्त्वस्य चर्चा कर्तव्या भवति वा आत्मतत्त्वस्य स्वरूपं ज्ञेयं भवति चेत् एतस्यैव प्रकरणस्य अभ्यासः कर्तव्यः। अत्र सर्वम् आगच्छति। एकमेकं विशेषणं तादृशं प्रतिपादितं भगवत्पादैः। तर्हि निश्चलं चाञ्चल्यरहितम् अर्थात् शान्तं शाश्वतमप्रमेयमनघं निर्वाणशान्तिप्रदं तद्वद् इदं ब्रह्मतत्त्वम् आत्मतत्त्वं शान्तमस्ति, अर्थात् निश्चलमस्ति, नित्यमुक्तं, नित्यं मुक्तं, कदापि बद्धं नास्ति, मुक्तम् अस्ति। आत्मतत्त्वं कदापि केनापि सह बद्धं न भवति, अपितु मुक्तं भवति। अविभक्तमूर्ति अर्थात भेदरहितं स्वरूपम्। कदाचित् कदाचित् कुत्रचित् कुत्रचित् अस्माभिः अनुभूयते यद् अयं जनः भेदभावं करोति, भेदभावं जनयति। तर्हि भेदभावात्मिका वृत्तिः बुद्ध्याः वर्तते, आत्मनः नास्ति। आत्मतत्त्वदृष्ट्या समाना स्थितिः, किन्तु बुद्धिः भेदं जनयति, न बुद्धिभेदं जनयेत्, एतादृशमपि वाक्यम् आगच्छति। बुद्धौ बुद्ध्यां भेदबुद्धिः वा भेदवृत्तिः न कर्तव्या, किन्तु बुद्ध्याः स्वभावः वर्तते, यदि भेदं करोति चेत् सा बुद्धिरेव वर्तते। एका माता भवति, तस्याः द्वौ पुत्रौ भवतः, तर्हि एकः पुत्रः तथा विचारयति, इयं माता तम् अधिकं लालयति पालयति, मां न लालयति पालयति। बाल्यावस्थायां तु का बुद्धिः, कः आत्मा इति तु सः बालकः न जानाति, किन्तु तथापि सः विचारयति, कदाचित् कदाचित् अनुभवमपि करोति, यदत्र तु पक्षपातः भवति। मम माता मम भ्रातरि स्निह्यति, मयि न स्निह्यति, तर्हि मया किं कर्तव्यं? तर्हि एतस्मिन् सन्दर्भे अत्र उक्तं वर्तते यत् भेदात्मिका दृष्टिः या वर्तते सा भेदात्मिका दृष्टिः बुद्धितत्त्वस्य वर्तते, आत्मतत्त्वस्य नास्ति। आत्मा नित्यशुद्धबुद्धः, तद्वत् अत्र उक्तं नित्यमुक्तम् अविभक्तमूर्ति अर्थात् भेदरहितस्वरूपं, भेदरहितं तस्य स्वरूपम् एकं दर्शितम्। आत्मतत्त्वं कदापि भेदं न करोति। एवं च यदा अस्माभिः भेदः न क्रियते तस्मिन् समये एव अवगन्तव्यं यदस्माकम् आत्मतत्त्वम् इदानीं प्रस्फुटितम्, आत्मस्वरूपम् अस्माभिः ज्ञातम्, अतः अत्र भेदः न भवति। अर्थात् समाना दृष्टिः, सर्वत्र समभावः। एतादृशं यद् ब्रह्मतत्त्वमस्ति तद् ब्रह्मतत्त्वम् अखण्डम् अविभक्तं च वर्तते। तस्य ब्रह्मतत्त्वस्य त्वया अहर्निशं चिन्तनं कर्तव्यमस्ति। अस्तः भवति सूर्यास्तः, तर्हि कस्य अस्तः भवति? यस्य उदयः भवति। यस्य उदयः अस्ति तस्य अस्तः अस्ति, किन्तु यस्य उदयः एव नास्ति तस्य, तर्हि आत्मतत्त्वं न उदेति, अतः अस्ताचलं न गच्छति। पुनरेकवारम् अत्र श्रद्धया भावेन एतत् श्रोतव्यं। किं ब्रह्मतत्त्वस्य स्वरूपं किम्, आत्मतत्त्वस्य स्वरूपं किं, महावाक्यस्य तत्त्वमसि इति महावाक्यस्य
वास्तविकं स्वरूपं किं, तस्य तात्पर्यं किम्, एतत् सर्वमत्र आगच्छति। विलक्षणः अस्ति आत्मा, वैलक्षण्यम् आत्मतत्त्वस्य, किन्तु विभिन्नता नास्ति। आत्मतत्त्वस्य, आत्मतत्त्वं तु सर्वेषां समानम्। अत एव हनुमान् कथयति, भगवन्तं रामचन्द्रं सम्प्राप्य हनुमान् वदति, जीवबुद्ध्या त्वदंशकः आत्मबुद्ध्या त्वमेवाहम् इति मे निश्चिता मतिः। अत्र शारीरिकदृष्ट्यापि परिचयं दातुं शक्यते, जीवबुद्ध्यापि परिचयं दातुं शक्यते, आत्मबुद्ध्यापि परिचयं दातुं शक्यते। किन्तु अत्र किं कथयति हनुमान्? कथयति देहबुद्ध्या तु दासोऽस्मि। दैहिकदृष्ट्या यदि विचारः क्रियते चेदहं भवतां दासः, जीवबुद्ध्या यदि परिचयः दीयते चेदहं भवताम् अंशः, किन्तु आत्मबुद्ध्या परिचयः दीयते चेत् समानत्वं वर्तते। समानी वाकुतिः समाना हृदयानि वः, अस्माकं स्थितिः समाना वर्तते। तर्हि अत्र पुनः उक्तं यत् एतस्य आत्मतत्त्वस्य अयमेकः स्वभावः यदत्र भेदः नास्ति। अत एव शास्त्रेषु उक्तं भेदकृत् पापकृत् भवति। यः भेदं करोति सा बुद्धिः अस्ति, एवं च कदाचित् पापं बुद्ध्या भवति। न तु शरीरेण भवति, न तु आत्मना भवति, अपि तु बुद्ध्या भवति। किन्तु अत्र भेदः नास्ति, स्पष्टता वर्तते, निर्भेदात्मिका स्थितिः। अत्र अस्माभिः विचार्यते यदत्र कश्चिदेकः वक्ता व्याख्यानं ददाति, अन्येपि सर्वेपि श्रोतारः शृण्वन्ति, किन्तु दैहिकदृष्ट्या, मानसिकदृष्ट्या, बुद्धिदृष्ट्या, ज्ञानदृष्ट्या अत्र एकः वक्ता अस्ति, बहवः श्रोतारः सन्ति। किन्तु आत्मतत्त्वदृष्ट्या यदि विचारः क्रियते चेत् न कश्चित् एकः व्याख्यानं ददाति, न अन्ये केचन शृण्वन्ति, अपि तु सर्वेपि व्याख्यानं यच्छन्ति, सर्वेपि शृण्वन्ति। अत्र भेददृष्टिः नास्ति। कारणम् आत्मतत्त्वदृष्ट्या तु अस्माकं सर्वेषां स्थितिः समाना वर्तते, सर्वेषामपि स्थितिः समाना। यादृशी स्थितिः मम, तादृशीरेव स्थितिः भवतां सर्वेषाम्, अर्थात् अस्माकं सर्वेषां स्थितिः समाना। कारणम् अत्र द्वैतभावः नास्ति। द्वैतभावं जनयति सा बुद्धिः, अद्वैतभावं जनयति सा आत्मा। आत्मतत्त्वं तादृशं वर्तते यत्र अद्वैतत्वम्, अद्वैतस्वभावः इति अत्र उक्तम्। एतत् सर्वमपि आत्मनि लयं प्राप्नोति। अर्थात् अस्माकं शरीरे यानि तत्त्वानि सन्ति, अर्थात् ज्ञानेन्द्रियाणां, कर्मेन्द्रियाणां, महाभूतानां यानि तन्मात्राणि सन्ति, वा याः तन्मात्राः सन्ति, तासां सर्वासाम् एतेषां सर्वेषामपि तत्त्वानां यदि कुत्रचित् लयः भवति चेत् सः लयः भवति आत्मनि। आत्मनि लयः भवति एतेषां सर्वेषाम्। अत एव भवतु आत्मा शरीरे किमपि न करोति, किन्तु यदि आत्मा न भवति चेत् अन्यानि अवयवानि, अन्यानि इन्द्रियाणि किमपि कर्तुं न प्रभवन्ति। अयं किमपि न करोति, किन्तु एतस्य कारणेन सर्वे सर्वं कुर्वन्ति। कीदृशं स्वरूपं दर्शितम् अस्ति आत्मनः। पुनरेकवारं तद् महत्त्वपूर्णं वाक्यं। शरीरे आत्मा किमपि न करोति, किन्तु आत्मा अस्ति इति कृत्वा सर्वाण्यपि इन्द्रियाणि कार्यान्वितानि सन्ति, सर्वाण्यपि अङ्गानि प्रवृत्तानि सन्ति। एकम् आत्मतत्त्वं निर्गच्छति, यः किमपि न करोति सः निर्गच्छति चेदपि सर्वं नष्टं भवति। ओह, एतादृशस्य आत्मतत्त्वस्य, ब्रह्मतत्त्वस्य अस्माभिः अहर्निशं चिन्तनं कर्तव्यम् इति अत्र कथनस्य तात्पर्यं वर्तते। आत्मा न दृश्यते, किन्तु शरीरे तस्य प्रकाशः अस्ति। अस्माकं शरीरे यत् तेजः अस्ति तस्य तेजसः कारणमपि आत्मा वर्तते।
आत्मा वर्तते। एतस्मिन् शरीरे अस्माभिः विचार्यते भालप्रदेशे ललाटे तेजः दृश्यते। शरीरस्य विविधेषु अङ्गेषु अस्माभिः दृष्टिः क्रियते चेत् अङ्गान्यपि शुद्धानि सन्ति, तेजयुतानि सन्ति, तेजोमयानि सन्ति, किन्तु तत् तेजः वर्तते आत्मनः। अस्माकं सर्वेषामपि अनुभवः वर्तते। यस्मिन् शरीरे आत्मा न भवति तत् शरीरं कीदृशं भवति? कतिपयकाले एव, अल्पेनैव कालेन तत् शरीरं पूर्णं कृष्णवर्णीयं भवति। तर्हि आत्मनः स्वरूपं किं? तद् अत्र दर्शयन्ति भगवत्पादाः। अर्थात् इदं चैतन्यं स्वरूपम् आत्मतत्त्वस्य। भेदं न जनयति, तद्वत् भ्रममपि न जनयति। भ्रमः अपि बुद्ध्याः स्वभावः। आत्मतत्त्वस्य कार्यं वर्तते भ्रमणायाः नाशः। यथा यथा विचरति अस्माकं साधवः, सन्यासिनः, महानुभावाः, सन्तचरणाः, जगद्गुरवः, पुराकाले यदा महापुरुषाः भूतलम् अवतरन्ति, पश्चात् ते अटन्ति, भ्रमन्ति, विहारं कुर्वन्ति, विचरणं कुर्वन्ति सर्वत्र। किमर्थं? भ्रमणा नष्टा भवेत्। अतः एकं महत्त्वपूर्णं वाक्यं। किं वाक्यं? भ्रमणेन भ्रमणा नष्टा भवति। अतः भ्रमणं। यस्तु संचरते देशान्, यस्तु सेवेत पंडितान्, तस्य विस्तारिता बुद्धि तैलबिन्दुरिवाम्भसि इति उक्तं वर्तते। तर्हि अनेन प्रकारेण अस्माभिः इदम् एकं ब्रह्मतत्त्वम्, आत्मतत्त्वं कीदृशं, तस्मिन् विषये अत्र भगवत्पादैः विविधाः विचाराः प्रदर्शिताः सन्ति, निरूपिताः सन्ति। एतेषामेव विशेषणानाम् अस्माभिः विशेषतः अपि अभ्यासः कर्तव्यः वर्तते, किन्तु अत्र कालानुरोधः। अतः द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः भगवच्चरणयोः समर्प्यते। पुनरेकवारं भवतां सर्वेषां धन्यवादः। धर्मस्य विजयो भूयाद्, धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद्, विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।